विश्वरादवेदो भग्नं निरुदिरममाभशोगश्यमयमावः जीवनं च दिशो दिशः दीपप्रज्वलनमुहूर्तः सुमुहूर्तमस्तु हरिः ओम् देवीं वाजमनिर्यन्ददेवास्तां विश्वरूपाभिशो वदन्ति सा नो मन्द्रे समोच्चं दोहानाधेनुर्वागस्मानवशुष्टदैदो अयं मुहूर्तः सुमुहूर्तमस्तु दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योति प्रचोदयात् ज्योति प्रज्वलन मुहूर्तः सुमुहूर्तमस्तु ओम ध्रुवन्ते राजा वरुणो ध्रुवन्तेवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवं ज्योति प्रज्वलन मुहूर्तः सुमुहूर्तमस्तु हरिः ओम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ज्योति प्रज्वलन मुहूर्तः सुमुहूर्त